सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां श्रुति स्मृति पुराणानां आलयं करुणालयं नमामि भगवत् पाद शंकरं लोकशंकरं श्री गुरुभ्यो नमः। मूक पंचशती स्तुति शतकम् पांडित्यं परमेश्वरि स्तुति विदौ नैवाश्रयन्ते गिरां वैरिंचान्यपि गुंफनानि विगलत् गर्वाणि शर्वाणि ते स्तोतुं त्वां परिपुल्ल नीलनलिन श्यामाक्षि कामाक्षि मां वाचाली कुरुते तथापि नितरां त्वत्पाद सेवादरः तापिच्चस्तबकत्विषेतनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमो मुषे पुररिपोः वामाङ्कसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोस्तु सततं तस्मै परं ज्योतिषे ये सन्ध्यारुणयन्ति शंकरजट कांतारचंद्रार्बकं सिंदूरन्तचये पुरंदरवधु सीमन्त सीमांतरे पुण्यं ये परिपक्वयन्ति भजतां कांचीपुरे माममे पायासुः परमेश्वर प्रणयिनी पादोद्भवा कापां सवः कामाडंबरपूरया शशिरुचा कम्रस्मितानां त्विषा कामारेरणुरागसिन्धुमदिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्बते कामाक्षीन पराक्रमप्रकटनं संभावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालिता शांतरा वामाक्षी जनमौलिभूषणमणिः वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चंद्रिका त्रिभुवने पुण्यात्मना मानने सीमा शून्य कवित्ववर्ष जननी या कापिकादंबिनी माराराति मनो विमोहन विदौ काचित्तमः कंदली कामाक्ष्याः करुणा कटाक्षलहरी कामाय मे कल्पताम् प्रौढ़द्वांत कदंबके कुमुदिनी पुण्यांकुरं दर्शयन् ज्योत्स्ना संगमने पिकोकमितुनं मिश्रं समुद्भावयन् कालिंदी लहरी दशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलशुषमैः तारुण्यनीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनो मनसिज
प्रागल्भ्य नाडिन्दमैहि कम्पातीरचरैर्गणस्तनबरैहि पुण्याङ्कुरैहि शाङ्करैहि नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजःसञ्चयपाटवेन किरणा नुष्णद्युतेर्मुष्णति काञ्चीमद्यकतापि दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केशरुचां चयैर्भ्रमरितं मन्दस्मितैः पुष्पितम् कान्त्या पल्लवितं पदाम्बुरहयोः नेत्रत्विषापत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमद्यमहामणिर्विजयते काचित्कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नाकादिराजस्तुता मूकानामपि कुर्वती सुरधुनी नीकाशवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेः आकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्यापरं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुकेलनं वितनुते नैश्चल्यमाबिभ्रती कम्पायास्तटसीं निकापितटिनी कारुण्यपातो मयी ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भाविके रेकायत्कचसीं निशेखरदशाम् नैशाकरी गाहते औन्नत्यं मुहुरेति येन समहान् मेणासकः साणुमान् कम्पातीरविहारिणा सशरणाः तेनैव दाम्ना वयम् अक्ष्णोश्च स्तनयो श्रिया श्रवणयोः बाह्वोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं दुह्यन्पयो जन्मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गणां ह्रेपयन् काञ्चीसीम्नि चकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः खण्डं चान्द्रमसंवतं समनिशम् काञ्चीपुरे केलिनम् कालायश्च वितस्करीं तनुरुचिं कर्णजपे लोचने तारुण्योष्मणकम्पचं स्तनबरं जङ्गास्पृशं कुन्तलम् भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके तन्वाणं निजकेलिसौदसरणिं नैसर्गिकीनां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अम्हो वञ्चन चुञ्चु किञ्चन भजे काञ्चीपुरीमण्डनम् पर्यायच्च विपाकशासनमणेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च ददति सौदाकरीं चातुरीं चूडालङ्क्रियमाणपङ्कजवणी वैरागमप्रदा
प्रक्रिया मुग्धस्मेरमुखी गणस्तनतटी मूर्चालमध्यांचिता काञ्ची सीमणिकामिनी विजयते काचिज्जगन्मोहिनी यस्मिन्नम्बभवत्कटाक्षरजनी मन्देऽपि मन्दस्मित ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनं द्रक्षामाक्षिकमाधुरी मदभर व्रीडाकरी वैकरी कामाक्षी स्वयमातनोत्यभिसृतिं वामे क्षणे वक्षणं कालिंदी जलकान्तयस्मितरुचि स्वर्वाहिनी पातसी प्रौढद्वान्तरुचस्फुटादरमहो लौहित्यसन्ध्योदये माणिक्योपलकुण्डलां शुशिकिनी व्यामिश्रधूमश्रियः कल्याणैकभ्रुवः कटाक्षशुषमाः कामाक्षिराजन्ति ते कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कचबरलसच्चन्द्रा चन्द्रावतंससधर्मिणी कविकुलगिरस्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते सरसवचसां वीची नीची भवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनोभवजित्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्ची भूषे कटाक्षतरङ्गितं भ्रमरितसरित्कूलः नीलोत्पलप्रभयाभया नत जनतमः खण्डी तुण्डीरसीम्नि विजृम्भते अचलतपसा मेकः पाकप्रसूनशरासन प्रतिभटमनोहारी नारीकुलैकशिकामणिः मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्तापिच्चाबाहा तमः परिपन्तिनः कुचबरनताः कुर्युः भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्ची भाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्तलबन्धुराः रुचिररुचिभिस्तापिञ्च श्रीप्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्ची लीलाविदौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविदये भूयासुर्मेकुरङ्गविलोचनाः कुसुमविशिकारातेः अक्षणां कुतूहलविभ्रमाः कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवणी सन्ता नानामरुन्तुदशेखराः नयनशरणेर्नेदी यांसः कदानुभवन्ति मे तरुणजलदश्यामाः शम्भोस्तपः फलविभ्रमाः अचरमपि शुन्दीनं मीणध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना
त्रिदश सदसामन्नम् किन्नम् गिरा च वितन्वती तिलकयति सा कम्पातीरम् त्रिलोचन सुन्दरी जननि भुवने चङ्क्रम् एहम् क्रियन्तमनेहसम् कुपुरुषकरभ्रष्टैः दुष्टैर्दनैरुदरम्बरिः तरुणकरुणे तन्द्रा शून्ये तरङ्गयलोचने नमति मयि ते किञ्चित् काञ्चीपुरीमणिदीपिके मुनिजनमनःपेटी रत्नं स्फुरत्करुणानटी विहरणकलागेहं काञ्चीपुरीमणिभूषणं जगति महतो मोह व्याधेन्द्रणां परमौषधं पुरहरदृशां सापल्यं मे पुरः परिजृम्भताम् मुनिजनमनो दाम्ने दाम्ने वचोमय जानवी हिमगिरितट प्राग बारायाक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन त्रितयसरसक्रीडा सौदाङ्गणाय नमो नमः मरकतरुचां प्रत्या देशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारम्भवाक्यपयोनिदेहे सुचरितफलं काञ्ची बाजोजनस्य पचेलिमं हिमशिखरिणो वंशस्य एकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानदी सखितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभटमहाप्रौढ प्रोद्यत्कवित्वकुमुद्वती नयति तरसा निद्रा मुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटी निकटे चरी निहतदुरितस्तोमा सोमार्दमुद्रितकुन्तला फलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु दिशणा पीड्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्रीः पात्रीवतं सितकुन्तलां जगति शमितस्तम्भां कम्पानदिनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतं स सधर्मिणी परिमलपरीपाकोद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैदे भावं शशिन्यरुणातपम् अपि च जनयन् कम्भोः लक्ष्मीम् अनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमयितुर्वामोत् सङ्गस्थलेन रसज्ञया सरसकविता बाजा काञ्चीपुरोदरसीमया तटपरिसरैर्निहाराद्रेर्वचोभिरकृत्रिमैः किमिव न तुलामस्मत् चेतो महेश्वरि गाहते नयनयुगलीम् आस्माकीनां कदानुपले ग्रहे विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहेशाणा गणस्तननमृताः सुकृतविभवाः प्राञ्चः काञ्चीवतं स दुरन्धराः मनसि जयशः पारम्पर्यं मरन्दजरिसुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं मधुरललितं
ಕಂ ಚಕ್ಷುರ್ಮಣೀಷಿ ಮನೋಹರಂ ಪುರವಿಜಯಿನ ಸರ್ವಸ್ವಂ ತತ್ಪುರಸ್ಕುರುತೆ ಕದಾ ಶಿಥಿಲಿತತಮೋ ಲೀಲಾಂ ನೀಲಾರವಿಂದ ವಿಲೋಚನಾಂ ದಹನ ವಿಲಸತ್ ಪಾಲಾಂ ಶ್ರೀಕಾಮಕೋಟಿಮುಪಾಸ್ಮಹೇ ಕರದೃತಲಸಚ್ಚೂಳಾಂ ಕಾಳಾರಿಚಿತ್ತಹರಾಂ ಪರಾಂ ಮನಸಿಜಕೃಪಾಲೀಲಾಂ ಲೋಳಾಲಕಾಮಲಿಕೇಕ್ಷಣಾಂ ಕಲಾಲೀಲಾಶಾಲಾ ಕವಿಕುಲವಚಃ ಕೈರವವಣೀ ಶರಜ್ಯೋತ್ಸ್ನಾಧಾರಾ ಶಶಧರ ಶಿಶುಶ್ಲಾಘ್ಯ ಮುಕುಟೀ ಪುನೀತೇನ ಕಂಪಾ ಪುಲಿನ ತಟ ಸೌಹಾರ್ದ ತರಳಾ ಕದಾ ಚಕ್ಷುರ್ಮಾರ್ಗಂ ಕನಕಗಿರಿ ದಾನುಷ್ಕ ಮಹಿಷಿ ನಮಸ್ತಾನ್ನಂರೇಭ್ಯಃ ಸ್ತನಗರಿಮಗರ್ವೇಣ ಗುರುಣಾ ದದಾನೇಭ್ಯಶ್ಚೂಡಾಭರಣಂ ಅಮೃತಸ್ಯಂದಿ ಶಿಶಿರಂ ಸದಾ ವಾಸ್ತವ್ಯೇಭ್ಯಃ ಸವಿದ ಭುವಿ ಕಂಪಾಕ್ಯ ಸರಿತೇ ಯಶೋ ವ್ಯಾಪಾರೇಭ್ಯಃ ಸುಕೃತ ವಿಭವೇಭ್ಯೋ ರತಿಪತೇಃ ಅಸೂಯಂತಿ ಕಾಚಿನ್ ಮರಕತರುಚೋನಾಕಿ ಮುಕುಟೀ ಕದಂಬಂ ಚುಂಬಂತಿ ಚರಣನಕ ಚಂದ್ರಾಂಶು ಪಟಲೈಃ ತಮೋ ಮುದ್ರಾಂ ವಿದ್ರಾವಯತು ಮಮ ಕಾಂಚೀರ್ನಿಲಯನಾ ಹರೋತ್ಸಂಗ ಶ್ರೀಮನ್ ಮಣಿಗೃಹ ಮಹಾದೀಪ ಕಲಿಕಾ ಅನಾದ್ಯಂತ ಕಾಚಿತ್ ಸುಜನ ನಯನಾನಂದ ಜನನೀ ನಿರುಂದಾಣ ಕಾಂತಿಂ ನಿಜ ರುಚಿ ವಿಲಾಸೈರ್ಜಲಮುಚಾಂ ಸ್ಮರಾರೇಸ್ತಾರಲ್ಯಂ ಮನಸಿ ಜನಯಂತಿ ಸ್ವಯಮಹೋ ಗಲತ್ ಕಂಪಾ ಶಂಪಾ ಪರಿಲಸತಿ ಕಂಪಾ ಪರಿಸರೇ ಸುಧಾಡಿಂಡೀರ ಶ್ರೀಃ ಸ್ಮಿತರುಚಿಷು ತುಂಡೀರ ವಿಷಯಂ ಪರಿಷ್ಕುರ್ವಾಣಾಸೌ ಪರಿಹಸಿತ ನೀಲೋತ್ಪಲ ರುಚಿಃ ಸ್ತನಾಭ್ಯಾಂ ಆನಮ್ರಾ ಸಬಕಯತು ಮೇ ಕಾಂಕ್ಷಿತ ತರುಂ ದೃಶಾಮೈಷಾ ನೀನಾಂ ಸುಕೃತ ಫಲ ಪಾಂಡಿತ್ಯ ಗರಿಮಾ ಕೃಪಾದಾರಾ ದ್ರೋಣೀ ಕೃಪಣ ದಿಶನಾಣಾಂ ಪ್ರಣಮತಾಂ ನಿಹಂತ್ರೀ ಸಂತಾಪಂ ನಿಗಮ ಮುಕುಟೋತ್ತಂ ಸಕಲಿಕಾ ಪರಾಕಾಂಚೀ ಲೀಲಾ ಪರಿಚಯವತಿ ಪರ್ವತ ಸುತಾ ಗಿರಾಂಣೀವಿ ದೇವಿ ಗಿರಿಶ ಪರತಂತ್ರ ವಿಜಯತೆ ಕವಿತ್ವ ಶ್ರೀಕಂದಃ ಸುಕೃತ ಪರಿಪಾಟಿ ಹಿಮಗಿರೇ ವಿಧಾತ್ರಿ ವಿಶ್ವೇಶಾಂ ವಿಷಮಶರವೀರಧ್ವಜಪಟಿ ಸಖೀ ಕಂಪಾನದ್ಯಾಃ ಪದಹಸಿತ ಪಾದೋಜಯುಗಳೀ ಪುರಾಣೀ ಪಾಯಾಣ್ಣಃ ಪುರಮತನ ಸಾಮ್ರಾಜ್ಯ ಪದವೀ ದರಿದ್ರಾಣಾ ಮಧ್ಯೆ ದರದಳಿತ ತಾಪಿಚ್ಚ ಸುಷಮಾಃ ಸ್ತನಾಭೋಗ ಕಾಂತಾಃ ತರುಣ ಹರಿಣಾಂ ಕಾಂಕಿತ ಕಚಾಃ ಹರಾದೀನಾನಾ ವಿಬುಧ ಮುಕುಟೀ ಚುಂಬಿತ ಪದಾಃ ಕದಾ ಕಂಪಾತೀರೇ ಕಥಯ ವಿಹರಾಮೋ ಗಿರಿಸುತೇ ವರೀವರ್ತುಸ್ತೇ ಮಾ ತ್ವಯಿ ಮಮ ಗಿರಾಂ ದೇವಿ ಮನಸಃ ನರೀ ನರ್ತು ಪ್ರೌಢಾ ವದನ ಕಮಲೀ ವಾಕ್ಯ ಲಹರೀ ಚರೀ ಚರ್ತು ಪ್ರಜ್ಞಾ ಜನನಿ ಜಡಿಮಾನಃ ಪರಜನೇ ಸರೀ ಸರ್ತು ಸ್ವೈರಂ ಜನನಿ ಮಯಿ ಕಾಮಾಕ್ಷಿ ಕರುಣಾ ಕ್ಷಣಾತಿ ಕಾಮಾಕ್ಷಿ ಭ್ರಮರ ಸುಷಮಾ ಶಿಕ್ಷಣ ಗುರುಃ ಕಟಾಕ್ಷ ವ್ಯಾಕ್ಷೇಪಃ ಮಮ ಭವತು ಮೋಕ್ಷಾಯ ವಿಪದಾಂ ನರೀ ನರ್ತು ಸ್ವೈರಂ ವಚನ ಲಹರೀ ನಿರ್ಜರ ಪುರೀ
सरिद्वीचे नीचे करणपटुरास्ये मम सदा पुरस्तान्मे भूयः प्रशमनपरस्तान्मम रुजां प्रचारस्ते कम्पा तटविहृतिसम्पादिनि दृशोः इमां याञ्चामूरी कुरु सपदि दूरी कुरु तमः परिपाकं मत्कं सपदि बुधलोकञ्च नयमाम् उदञ्चन्ति काञ्ची नगरनिलये त्वत्करुणया समृद्धा वाग्दाटी परिहसितमाद्वी कवयताम् उपादत्ते मार प्रतिभटजटाजूटमुकुटी कुटीरोल्लासिन्याः शतमकतटिन्या जयपटी श्रियं विद्यां दद्यात् जननि नमतां कीर्तिममितां सुपुत्रान् प्रादत्ते तव जटिति कामाक्षि करुणा त्रिलोक्यामाधिक्यं त्रिपुरपरिपन्ति प्रणयिने प्रणामस्त्वत्पादे शमितदुरिते किं न कुरुते मनस्तम्भं स्तम्भं गमयदुपकम्पं प्रणमतां सदा लोलं नीलं चिकुरजितलोलम्बनिकरं गिरां दूरं स्मेरं धृतशशिकिशोरं पशुपतेः दृशां योग्यं भोग्यं तुहिनगिरिभाग्यं विजयते गणश्यामान् कामान्तक महिषि कामाक्षि मधुरान् दृशां पाता नेतान् अमृतजलशीतान् अनुपमान् भवोत्पाते बीते मयि वितरणाते दृढभवन् मनःशोके मूके हिमगिरिपताके करुणया नतानां मन्दानां भवनिगलबन्धाकुलधियां महान्द्यं रुन्दानाम् अभिलषितसन्तानलतिकां चरन्तीं कम्पायाः तटभुवि सवित्रीं त्रिजगतां स्मरामस्तां नित्यं स्मरमतन जीवातु कलिकां परा विद्या हृद्याश्रित मदन विद्यामरकत प्रभानीला लीला परवशित शूलायुधमनाः तमः पूरं दूरं चरणनत पौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे अहन्ताख्यामत्कं कबलयति हा हन्त हरिणी हठात् संविद्रूपं हरमहिषि सस्याङ्कुरमसौ कटाक्षव्याक्षेप प्रकटहरिपाषाणपटलैः इमामुच्चैरुच्चाटय झटिति कामाक्षि कृपया बुदेवा मूके वा तव पतति यस्मिन् क्षणमसौ कटाक्षः कामाक्षी प्रकटजडिमक्षोदपटिमा कतङ्कारं नास्मै करमुकुलचूडालमुकुटाः नमो वाकं ब्रूयुः नमुचि परिपन्ति प्रभृतयः प्रतीचीं पश्यामः प्रकटरुचिनीवारकमणी प्रभासद्रीचीनां प्रदलितषडाधारकमलां चरन्तीं सौषुम्णे पतिपरपवेन्दुप्रविगलत् सुदार्द्रां कामाक्षीं परिणतपरञ्ज्योतिरुदयां जम्बाराति प्रभृतिमुकुटीः पादयोः पीटयन्ति
గుంపాన్ వాచాం కవిజన కృతాన్ స్వైరమారామయంతి శంపాలక్ష్మీ మణిగణ రుచ పాటలైః ప్రాపయంతి కంపాతీరే కవి పరిషదాం జృంభతే భాగ్యసీమా చంద్రాపీడాం చతురవదనాం చంచలాపాంగలీలాం కుందస్మేరాం కుచభరణతాం కుంతలోద్ధూతభృంగాం మారారాతేర్మదనశికినం మాంసలం దీపయంతీం కామాక్షీం తాం కవికులగిరాం కల్పవల్లీం ఉపాసే కాళాంబోధ ప్రకర సుషమాం కాంతిభిస్తర్జయంతి కళ్యాణానాం ఉదయసరణిః కల్పవల్లీ కవీనాం కందర్పారేహే ప్రియసహచరీ కల్మషాణాం నిహంత్రీ కాంచీదేశం తిలకయతి సా కాపికారుణ్యసీమా ఊరీకుర్వన్ ఉరసిజతటే చాతురీం భూధరాణాం పాతోజానాం నయనయుగళే పారిపంత్యం వితన్వన్ కంపాతీరే విహరతి రుచ మోగయన్ మేఘశైలీ కోకద్వేషం శిరసి కలయన్ కోపి విద్యా విశేషః కాంచీలీలా పరిచయవతి కాపితాపిచ్చ లక్ష్మీః జాడ్యారణ్యే హుతవః శిఖా జన్మభూమి కృపాయాః మాకందశ్రీర్మధురకవితా చాతురీ కోకిలానాం మార్గే భూయాన్ మమ నయనయోః మాన్మతి కాపి విద్యా సేతుర్మాతర్మరకతమయః భక్తిభాజాం భవాబ్దౌ లీలాలోళా కువలయమయీ మాన్మతి వైజయంతి కాంచీభూషా పశుపతి దృశాం కాపికాళాంజనాళీ మత్కం దుఃఖం శితిలయతు తే మంజుళాపాంగమాలా వ్యావృణ్వాణా కువళయదళ ప్రక్రియా వైరముద్రాం వ్యాకుర్వాణ మనసి జమః రాజసామ్రాజ్య లక్ష్మీ కాంచీలీలా విహృతిరసికే కాంక్షితం న క్రియాసుః బంధచ్ఛేదే తవ నియమినాం బద్ధదీక్షాః కటాక్షాః కాళాంబోధే శశిరుచిదళం కైతకం దర్శయ మధ్యే సౌదామిని మధులిహాం మాళికాం రాజయంతి హంసారావం వికచకమలే మంజుముల్లాసయంతి కంపాతీరే విలసతి నవా కాపికారుణ్య లక్ష్మీః చిత్రం చిత్రం నిజ మృదుతయా భర్త్సయన్ పల్లవాళీ పుంసాం కామాన్ భువి చ నియతం పూరయన్ పుణ్యభాజాం జాతశైలాన్నతు జలని దేహే స్వైర సంచారశీలః కాంచీభూషా కలయతు శివం కోపి చింతామణిర్మే తామ్రాంబోజం జలద నికటే తత్ర బందూక పుష్పం తస్మిన్ మల్లీ కుసుమ సుషమాం తత్ర వీణా నినాదం వ్యావృణ్వాణ సుకృతలహరీ కాపి కాంచీ నగర్యాం ఐషాణీ సా కలయతి తరాం ఐంద్రజాలం విలాసం ఆహారాంశం త్రిదయ సదసాం ఆశ్రయే చాతకానాం ఆకాశోపర్యపి చ కలయన్ ఆలయం తుంగమేషాం కంపాతీరే విహరతి తరాం కామధేను
कवीनां मन्दस्मेरो मदन निगम प्रक्रिया संप्रदायः आर्द्रीभूतैः अविरलकृपैः आतलीला विलासैः आस्थापूर्णैः अधिकचपलैः अञ्चिताम्बोजशिल्पैः कान्तैर्लक्ष्मीललितभवनैः कान्तिकैवल्यसारैः काश्मल्यं नः कबलयतु सा कामकोटिकटाक्षैः आदून्वन्त्यै तरलनयनैः आङ्गजीं वैजयन्तीम् आनन्दिन्यै निजपदजुषाम् आतकाञ्चीपुरायै आस्माकीनं हृदयमखिलैः आगमानां प्रपञ्चैः आराध्यायै स्पृहयति तराम् आदिमायै जनन्यै दूरं वाचां त्रिदश सदसां दुःखसिन्धोस्तरित्रं मोहक्ष्वेलक्षितिरुहवने क्रूरदारं कुटारं कम्पातीरप्रणयि कविभिः वर्णितोद्यच्चरित्रं शान्त्यै सेवे सकलविपदां शाङ्करं तत्कलत्रं खण्डीकृत्य प्रकृतिकुटिलं कल्मषं प्रातिभश्री शुण्डीरत्वं निजपदजुषां शून्यतन्द्रं दिशन्ति तुण्डीराख्यै महति विषये स्वर्णवृष्टिप्रदात्री चण्डी देवी कलयति रतिं चन्द्रचूडालचूडे येन ख्यातो भवति स गृही पूरुषो मेरुदन्वा यदृक्कोणे मदननिगम प्राभवं बोभवीति यत्प्रीत्यैव त्रिजगदधिपः जृम्भते किं पचाणः कम्पातीरे सजयति महान् कश्चिदोजो विशेषः धन्या धन्या गतिरिह गिरां देवि कामाक्षि यन्मे निन्द्यां विन्द्यात् सपदि जडतां कल्मषादुन्मिषन्तीं साध्वी माध्वी रसमधुरता भञ्जिनी मञ्जुरीतिः वाणी वेणी जटिति वृणुतात् स्वर्दुनी स्पर्दिनी मां यस्या वाटी हृदयकमलं कौसुमी योगबाजां यस्याः पीठी सततशिशिरा शीकरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् काङ्क्षितानि एका माता सकलजगतां ईयुषी ध्यानमुद्रां एकां राधीश्वरचरणयोः एकतानां समिन्दे ताटङ्कोन्द्यन्मणिगणरुचा ताम्रकर्णप्रदेशा तारुण्यश्रीस्तबकितनुः तापसी कापि बाला दन्ता दन्ति प्रकटनकरी दन्तिभिर्मन्दयानैः मन्दाराणां मदपरिणतिं मत्नती मन्दहासैः अङ्कुराभ्यां मनसि जतरोः अङ्कितो राकाकुचाभ्याम् अन्तः काञ्चि स्फुरति जगताम् आदिमा कापि माता त्र्यम्बककुटुम्बिनी त्रिपुरसुन्दरीम् इन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दिनीं मातृकाम् बनन्ति विबुधोत्तमा विहृतिमेव कामाक्षिते महामुनिमनोनटी महितरम्यकम्पातटी कुटीरकविहारिणी
कुटिल बोध संहारिणी सदा भवतु कामिनी सकल देहिनां स्वामिनी कृपातिशय किंकरी मम विभूतये शांकरी जडाः प्रकृति निर्दना जन विलोचना रुन्तुदा नरा जननी वीक्षणम् क्षणमवाप्य कामाक्षिते वचस्सु मधुमाधुरीं प्रकटयन्ति पौरंदरी विभूतिषु विडम्बना वपुषि मान्मतीं प्रक्रियां धनस्तन तटस्फुट स्फुरित कंचुली चंचली कृतत्रिपुरशासना सुजनशीलितोपासना दृशो सरणिमश्रुते मम कदानु कांचीपुरे परा परम योगिना मनसि चित्कला पुष्कला कवींद्र हृदये चरी परिगृहीत कांचीपुरी निरूढ करुणा जरी निखिल लोक रक्षा करी मनःपददवीयसी मदन शासन प्रेयसी महागुणगरीयसी मम दृशोस्तु नेदीयसी धनेन नरमामहे कलजनान्न सेवामहे न चापालमयामहे भवभयान्न दूयामहे तिरां तनुमहेतरां मनसि किञ्च काञ्चीरत स्मरान्तक कुटुम्बिनी चरण पल्लवोपासनां सुराः परिजना वपुः मनसि जाय वैरायते त्रिविष्टपणितम्बिनी कुचतटी च केलीगिरिः गिरःसुरभयो वयः तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणं निपतितस्य कामाक्षिते पवित्रय जगत्त्रयी विबुधबोध जीवातुभिः पुरत्रय विमर्दिनः पुलक कंचुली दायिभिः भवक्षय विचक्षणैः व्यसनमोक्षणैर्वीक्षणैः निरक्षरशिरोमणिं करुणयैव कामाक्षिमां कदा कलितकेलनाः करुणयैव काञ्चीपुरे कलाय मुकुलद्विषः शुभकदम्ब पूर्णाङ्कुराः पयोदरबरालसाः कविजनेषु ते बन्धुराः पचेलिमकृपारसाः परिपतन्ति मार्गे दृशोः अशोध्यमचलोद्भवं हृदयनन्दनं देहिनाम् अनर्गमधिकाञ्चितत् किमपि रत्नमुद्योतते अनेन समलङ्कृता जयति शङ्कराकस्थली कदास्य मम मानसं व्रजति पेटिका विभ्रमं परामृतजरीप्लुता जयति नित्यमन्तञ्चरी भुवामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोश्रिता सततमेव काञ्चीपुरे ममान्वहमहं मतिः मनसि भातु माहेश्वरी तमो विपिनदाविनं सततमेव काञ्चीपुरे विहाररसिका परा परमसंविदुर्वीरुहे कटाक्षनिगलैर्दृढं हृदयदुष्टदन्तावलं चिरं नयतु मामकं त्रिपुरवैरिसीमन्तिनी त्वमेव सति चण्डिका त्वमसि देवि चामुण्डिका त्वमेव परमातृका त्वमपि योगिनी रूपिणी त्वमेव किल शाम्भवी त्वमसि कामकोटिजया त्वमेव विजया त्वयि त्रिजगदम्ब किं ब्रूमहे परे जननि पार्वती प्रणतपालिनि प्रातिभ प्रदात्रि परमेश्वरी त्रिजगदाश्रिते शाश्वते त्र्यम्बक कुटुम्बिनी त्रिपद संगिनी त्रीक्षणे त्रिशक्तिमयि वीक्षणं मयि निदेहि क
कामाक्षिते मनो मधुकरोत्सवं विदधति मनीषाजुषं स्वयं प्रभव वैकरी विपिन वीतिकालंबिनी अहो शिशिरिता कृपा मधुरसेन कंपातटे चराचर विदायिनी चलति कापि चिन्मंजरी कलावती कलाभृतो मुकुटसीम्नी लीलावती स्पृहावती महेश्वरे भुवनमोहने बास्वती प्रभावती रमे सदा महितरूप शोभावती त्वरावती परे सतां गुरुकृपाम्बुदारावती त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणार्द्रया तदपि रक्षणं नीयते त्वयैव करकोपया नयनपावके हूयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते चराचर जगन्मयीं सकलहृण्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दश दिशां निशाहर्मयीं परां सततसन्मयीं मनसि चिन्मयीं शीलये जय जगदम्बिके हर कुटुम्बिने वक्त्ररुचा जितशरदम्बुजे गणविडम्बिने केशरुचा परमवलम्बनं कुरु सदा पररूपदरे मम गतसंविदो जडिमडम्बर ताण्डविनः भुवन जननी भूषा भूतचंद्रे नमस्ते कलुषशमनी कंपातीरगेखे नमस्ते निखिल निगम वेद्ये नित्यरूपे नमस्ते परशिवमयी पाशच्छेदहस्ते नमस्ते क्वणत् कांची कांची पुरमणि विपंची लयजरी शिरः कंपा कंपा वसतिरणुकंपा जलनिधि गणश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाक्षी कामाक्षी हरनटन साक्षी विहरता समर विजय कोटि साधका नंद दाटी मृदगुणु परिपेटी मुख्य कादंब वाटी मुनिनुत परिपाटी मोहिता जांड कोटि परमशिव वदूटि पातु मां काम कोटि इमं परवर प्रदं प्रकृति पेशलं पावनं परापर चिदाकृति प्रकटन प्रदीपायितं स्तवं पठति नित्यदा मनसि भावयन्नम्बिकां जपैरलमलम्मकैः अधिकदेह संशोषणैः स्तवं पठति नित्यदा मनसि भावयन्नम्बिकां जपैरलमलम्मकैः अधिकदेह संशोषणैः इति स्तुतिशतकं सम्पूर्णं श्रीगुरुभ्यो नमः।